श्रीबालाहृदयम् अस्य श्रीबालदेव्या हृदयमहामन्त्रस्य सदाशिवः रुचिः अनुष्टुप्छन्दः बाला त्रिपुरसुन्दरी देवता मम बाला त्रिपुरसुन्दरी देवता प्रीत्यर्थे जपे विनियोगः ध्यानं वन्दे देवीं शिवां बालां भास्वन्मण्डलमध्यगां चन्द्राननां तप्तचामीकरसमप्रभां नृत्यत्कञ्चननेत्रस्य लोचनात्यन्तवल्लभां मध्यभागे लसत्काञ्ची मणिमुक्ता विनिर्मितां पदविन्यस्तहंसालीं शुकनासा विराजितां करिशुण्डोरुयुगलां मत्तकोकिलनिःस्वनां पुस्तकं जपमालां च वरदाभयपाणिनीं कुमारी वेशशोभाढ्यां कुमारी वृन्दमण्डितां विद्रुमादरशोभाढ्यां विद्रुमालिनकालिकां क्वनत्काञ्चीं कलानाथ समानरुचिराननां मृणालबाहुलतिकां नानारत्नविराजितां करपद्मसमानाभां पादपद्मविराजितां चारुचाम्पेयवसनां देवदेव नमस्कृतां चन्दनेन्दुविलिपाङ्गी रोमराजी विचित्रितां तिलपुष्पसमानाभां नासारत्नसमन्वितां गजगण्डनितम्भाभां रम्भाजङ्गविराजितां हरिविष्णुमहेन्द्राद्यै पूज्यश्रीपादपङ्कजां कल्याणीं कमलां कालीं कुञ्चिकां कमलेश्वरीं पावनीं परमां शक्तिं पवित्रां पावनीं शिवां भवानीं भवपाशग्नीं भीतिहां भुवनेश्वरीं भवानीं भवशक्तिं च बेरुण्डां मुण्डमालिनीं जलन्धर्गिर्युत्सङ्गां पूर्णगिर्युनुरागिणीं कामरूपं च कामाख्यां देवी कोटकृतालयाम् ओङ्कारपीठनिलयां महामायां महेश्वरीं विश्वेश्वरीं च मधुरां नानारूपाकृतापुरीं ऐं क्लीं सौः त्रयक्षरां बालां तद्विलोमां कुमारिकां हौः ऐं हंसः नमो देवी त्रिपुरां जीवभैरवीं नारदो यस्य देवर्षिः महाशान्तिफलप्रदां ॐ नमो श्रीमहालक्ष्मी लक्ष्मीं त्रिपुरभैरवीं ॐ ह्रीं जूं सः प्राणगन्तिः द्विदार्घकवचद्वयं यं सञ्जीविनी देवी मृतान् जीवत्वदायिनी फ्रेहि फ्रं न फलवरयुं श्रों श्रों अमृतमावदेत् श्रावय श्रावय तथा व्रीं व्रीं मृत्युञ्जाभिधा ॐ नमो प्रथमाभाष्यकाली बीजं द्विधा पठेत् खर्चद्वयं तथा माया आगामि पदमावदेत् मृत्युं चिन्ति तथा बिन्दिं महामृत्युञ्जयो भवेत् तव शब्दं ममाभाष्य खड्गेन च विदारय द्विधा भाष्य महेशानि तदन्ते वर्णिसुन्दरी यं देवी महाविद्या आगामि कालवञ्चिनी पातदीर्पदलाकारं वाग्भवं रसनातले विचिन्त प्रजप्रेतञ्च महाकविर्भवेद्भुवं मध्याह्ने कामराजाख्यं जपा कुसुमसन्निभं विचिन्त हदिमध्ये तु तच्च मन्त्रं जपेत् प्रिये धर्मात् काममोक्षाणां भाजनो जायते ध्रुवं कार्तीयं चन्द्रसङ्काशं सायङ्काले विचिन्त्य च प्रजपे तत्र देवेशी जायते मदनोपमः वाग्भवं कामराजं च तार्तीयं वर्णिवल्लभाम् अयुतं प्रजपे नित्यम् आगामी कालो वक्ष्यते त्रिकोणं चक्रमालिक्य मायायुक्तं महेश्वरी तस्योपरि लिखेत् पद्मं मातृका मन्त्रगर्भितं तस्योपरि समास्तीर्य चासनं रक्तवर्णकं तस्योपरि विषयदेवी साधकः वाक्मुखो निशि क्रमेण प्रजपे दर्भान् वागादिनेतः शुचि मण्डलत्रितये देवी प्राप्यते सिद्धिरुत्तमा नवयोन्यात्मकं चक्रं पूजयेच्छास्त्रवर्त्मना प्रजपेद्यक्षरीं बालां सर्वसिद्धीश्वरो भवेत् यं यं चिन्तयन्ते कामं तं तं प्राप्नोति सर्वशः इदं तु हृदयं देवी तवाग्रे कथितं मया मम भाग्यं च सर्वस्वं ब्रह्मादीनां च दुर्लभं गोपनीयं त्वया भद्रे स्वयोनिरिव पार्वती शतावर्तेन देवेशि मानुषी वशमाप्नुयात् सहस्रावर्तना देवी देवा वै वशमाप्नुयुः लक्षमावर्तनाद्देवी शुनासीरः स्वकासनात् क्षणाक्ष्यवति तत्र वै किं पुनः क्षुद्रजन्तवः तस्मात् सर्वप्रयत्नेन ज्ञात्वा देवी जपेन्मुनं सर्वसिद्धिमाप्नोति सर्वदा सुखवान् भवेत् इति जालशम्बरमहातन्त्रे श्रीबालाहृदयम्।